सिमरन न दृश्यते। अधिगम्यं महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्ते प्रभाव्य च वैयाकरणसिद्धान्त कौमुदेयं विरच्यते। योग्यम्। किञ्चित् मां स्मारयति वा कियत् पर्यन्तम्? अहं पश्यामि सूत्रसङ्ख्या अहं पश्यामि किं 1928 अस्माया मेधास्रजो विनिः इति सूत्रपर्यन्तम् अभवत्। वार्तिक प्रचलति महोदय। इदानीं तद् सूत्रं तत्र बहूनि वार्तिकानि सन्ति। तानि वार्तिकानि इदानीं द्रष्टव्यानि सन्ति। एकनिमेषः अहं तत्र आनयामि इदानीं। सूत्रसङ्ख्या 1928 श्वः आरभ्य अहम् एतत् निष्कास्य स्थापयामि। कियदुक्तं 19228 अस्ति खलु? मम ध्वनिः सम्यक् श्रूयते न इदानीं? आं श्रूयते महोदय। रैट् रैट्। तदेकवारं सेट् भवितुं मया किञ्चित् समयः स्वीकृतः मम गृहे। कारणं तद् ग्रामः एषः वस्तुतः कश्चन ग्रामः। तेन तत्र नेट्वर्किङ्ग् समस्या अस्ति। तर्हि मम डाग् अहम् इदानीं तत्र अग्रे वातायने स्थापितवान् अस्मि। तेन कारणेन सेट् अभवत्। इदानीं सम्यक् भवेत्, कापि चिन्ता नास्ति। मम अत्र BSNL अस्ति, परन्तु मम BSNL बहु प्रातःकालतः बहु व्यस्तता अस्ति। मम पुत्र्याः वर्गाः भवन्ति, मम पत्न्याः वर्गाः भवन्ति। मम इण्टर्नेट् न प्राप्नोति अत्र गृहे। इण्टर्नेट् समस्या अस्ति। तर्हि मम वैयक्तिकम् इण्टर्नेट् करणीयमेव भवति। सर्वेषाम् आन्लैन् एव चलति। यथा मम प्रचलति। अस्तु, अग्रे आरम्भं कुर्मः। तत्र अस्माया मेधास्रजो विनिः इति तत्र सूत्रम् अस्माभिः दृष्टं। तदनन्तरं तत्र उदाहरणानि अपि दृष्टानि। अस्माया तत्र विनिप्रत्ययः विहितः। अस् माया असन्तशब्दाः माया मेधा स्रजः विनिः इति। तदनन्तरं पुनः तत्र उदाहरणाय यदा असन्तस्य उदाहरणं यशस्वी इति उक्तं। यशस्वान् माया मायावी व्रीह्यादिपाठादिनिठनौ मायी मायिकः किन्नन्दत्वात् कुः स्रग्वी इति तावत्पर्यन्तम् अस्माभिः दृष्टं। तदा स्रक् इति उदाहरणं। तदनन्तरं तत्र 7-8 वार्तिकानि सन्ति। भिन्न भिन्न शब्दानाम् एतत् करणीयमिति। यदा प्रथमं तत्र आमयस्य उपसंख्यानं दीर्घश्च इति वार्तिकम्। आमयस्य उपसंख्यानं दीर्घश्च। आमयस्य
उपसंख्यानं करणीयम् आमय इति शब्दस्य उपसंख्यानं करणीयं तत्र तेन सह इत्यर्थः आमय इति शब्दस्य उपसंख्यानं करणीयं दीर्घः च भवति इति दीर्घः च भवति इति आमय शब्दात् मत्वर्थे विनिः प्रत्ययः भवति प्रकृतेः दीर्घः च इत्यर्थः सूत्रार्थः तु तत्र दत्तः अस्ति वार्तिकस्य अर्थः पश्यतु अत्र आमयस्य एतदेव आमयस्य मत्वर्थे विनि प्रकृतेः दीर्घः च इत्यर्थः इति तस्य वार्तिकस्य अर्थः तर्हि आमय शब्दात् कथं भवति आमय शब्दात् किं किं भवति आमय शब्दात् मत्वर्थे विनि भवति रूपं किं दत्तमस्ति तत्र आमयावी इति शब्दः दत्तः अस्ति आमयावी आमयः नाम रोगः आमयः अस्य अस्ति इति आमयः अस्य अस्ति इति आमयावी इति शब्दः आमय शब्दात् अनेन सूत्रेण किं भवति विन्न प्रत्ययः भवति आमयावी प्रकृतेः दीर्घः इत्युक्ते आमय शब्दस्य दीर्घः भवति आमया इति दीर्घः भवति आमया एवं आमयावी इति तत्र रूपं भवति आमयावी इति तर्हि किं भवति अग्रे पश्यतु आमयावी अभवत् तर्हि तत्र सिद्धरूपं तु जातं सिद्धरूपम् अभवत् अग्रिमं वार्तिकमस्ति किं शृङ्गवृन्दाभ्याम् आरकन् इति अग्रिमं वार्तिकं एकनिमेषः अहं किञ्चित् मम फ्यान् स्थापयामि बहु मशकाः शृङ्गवृन्दाभ्याम् आरकन् इति आरकन् प्रत्ययविधायकं वार्तिकमस्ति एतत् आरकन् इति प्रत्ययः अनेन वार्तिकेन विधीयते शृङ्गवृन्द इति शब्दद्वयम् शृङ्गशब्दः वृन्दशब्दः शृङ्गशब्दात् वृन्दशब्दात् च मत्वर्थे आरकन् इति प्रत्ययः भवति आरकन् शृङ्गवृन्दाभ्याम् आरकन् इति मत्वर्थे प्रत्ययद्वयम् शृङ्गशब्दात् वृन्दशब्दात् मत्वर्थे कः प्रत्ययः आरकन् इति प्रत्ययः स्यात् इति आरकन् इति प्रत्ययः स्यात् शृङ्गम् अस्य अस्ति शृङ्गम् अस्य अस्ति शृङ्गम् अस्य अस्ति इति शृङ्गारकः शृङ्गम् अस्य अस्ति इति शृङ्गारक इति शब्दः शृङ्गं यस्य यदा हरिणः तस्य शृङ्गमस्ति तेन कारणेन हरिणः शृङ्गारकः शृङ्गम् अस्य अस्ति इति शृङ्गारकः तदनन्तरं पुनः तत्र शृङ्गशब्दात् आरक इति प्रत्ययः यस्य इति च इति अकारलोपः शृङ्गारक प्रथम एकवचने सुप्रत्ययरुत्वे विसर्गे शृङ्गारकः इति अस्तु वृन्दारकः वृन्दारको नाम वृन्दारकः इति कः भवति
वृन्दारकः यस्य वृन्दमस्ति सैन्यमस्ति वृन्दं येन सह एक झुण्ड येन सह भवति झुण्डवाला येन सह बहु अधिकजनाः सर्वदा भवन्ति एक वृन्दं वृन्दमिति समूहः वृन्दं नाम समूहः वृन्दम् अस्य अस्ति इति वृन्दम् अस्य अस्ति इति अनेन वार्तिकेन आरगन् प्रत्ययः तर्हि वृन्दारक इति शब्दः वृन्दारकः समूहयुक्तः येन सह सर्वदा यदा राजनेता भवति चेत् सः वृन्दारकः भवति किमर्थं तेन सह सर्वदा एक वृन्दं भवति सः वृन्दारकः भवति अस्तु तर्हि वृन्दारकः इति शब्दः शृङ्गारकः वृन्दारकः फलबर्हाभ्याम् इनच् इति अग्रिमं वार्तिकम् फलबर्हाभ्याम् इनच् इनच् प्रत्यय विधायकं सूत्रं फलशब्दात् बर्हशब्दात् फलशब्दः बर्हशब्दः फलशब्दात् किं किं तत्र तृतीयं वार्तिकमेतत् फलशब्दात् तथा बर्हशब्दात् मत्वर्थे इनच् प्रत्ययः स्यात् इति वार्तिकस्य अर्थः इनच् प्रत्ययः स्यात् फलिनः फलशब्दात् फलम् अस्य अस्ति इति फलवाला फलम् अस्य अस्ति इत्यर्थे फलशब्दात् इनच् प्रत्ययः भवति फलम् अस्य अस्ति इत्यर्थे फलशब्दात् इनच् प्रत्ययः भवति अस्तु तर्हि फलं प्लस इनच् फलिन इति शब्दः भवति फलिनः फल इन तत्र हकारस्य लोपः यस्येति च इति फल इन फलिन चकारस्य लोपः भवति इनच् इत्यत्र फलिन इति भवति फलिन अस्तु फलिनः इति पुनः बर्हिणः बर्हम् अस्य अस्ति इति बर्हिणः बर्हः नाम पुच्छः बर्हः नाम पुच्छः पूञ्छ यथा बर्हिन् इति एतस्यापि प्रयोगः अस्ति बर्हिः इति तस्य प्रयोगः भवति मयूरः मयूरः इत्यर्थेपि बर्हिन् शब्दः अस्ति अस्तु नाम फलं बर्हि बर्हम् अस्य अस्ति इति बर्हशब्दः बर्हशब्दात् किं भवति बर्हशब्दात् इनच् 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 नास्ति खलु किमस्य इनच् अस्ति खलु इनच् प्रत्ययः बर्ह इन यस्येति च इति अकारलोपः बर्ह इन बर्हिन बर्हिन इति भवति तत्र वार्तिकत्रयं बलबर्हाभ्याम् इनच् इति एकं हृदयचालूरन्यतरस्याम् इति अपरं तदनन्तरं शीतोष्णदृ प्रेमदसहने इति अपरम् एवमस्ति तर्हि इदानीम् अस्माकम् एतद् अभवत् एतद् वार्तिकं समाप्तं किम् इनच् प्रति इदानीं चतुर्थवार्तिकमस्ति चतुर्थं वार्तिकं किमस्ति चतुर्थं वार्तिकमस्ति हृदयाद् च आलुः अन्यतरस्यां हृदयाद् आलू भवति हृदयाद् आलू भवति आलुः इति प्रत्ययः हृदयालु इति शब्दः अस्ति खलु हृदयालुः तर्हि हृदयात् च आलुः अन्यतरस्याम् इति तत्र मधुपथे आलू इति
तत्र एवम् अस्ति के शब्दाः हृदयाद् च सूत्रस्य अर्थः कः भवति वार्तिकस्य हृदय शब्दाद् मत्वर्थे आलु मत्वर्थे विकल्पेन आलु प्रत्ययः भवति तदनुसारं तत्र इनिठनौ अपि भवति तद् वार्ति वैकल्पिकमस्ति तेन कारणेन तेन सह चकारग्रहणेन किं किं भवति तत्र इनि प्रत्ययः ठन् प्रत्ययः मतुप्पु प्रत्ययः एते त्रयः प्रत्ययाः अपि भवन्ति हृदय शब्दाद् वैकल्पिकमस्ति न हृदयाद् च इति ग्रहणेन अत इनि ठनौ इनि प्रत्ययः ठन् प्रत्ययः अन्यतरस्यां ग्रहणेन मतु प्रत्ययः च तर्हि आहत्य चत्वारः प्रत्ययाः भवन्ति हृदय शब्दात् आलुः इनि ठन् तदनन्तरं पुनः किमस्ति मतु तर्हि आलु प्रत्ययतः आरम्भं कुर्मः आलु इति प्रथमः प्रत्ययः आलु प्रत्ययः भवति चेत् आलु हृदय आलु हृदय आलु हृदय शब्दाद् आलु यस्य चैत्य अकारलोपः हृदयालु हृदयालु अर्थः करः हृदयम् अस्य अस्ति इति हृदयालु हृदयालु नाम किमस्ति हृदयम् अस्य प्रशस्तं हृदयम् अस्ति इति प्रशस्तं हृदयम् अस्य अस्ति इत्युक्ते सर्वेषां हृदयमस्ति केवलम् एकस्यैव हृदयमस्ति इति न परन्तु यस्य यस्य हृदयमस्ति ते सर्वे हृदयालु न भवति हृदयालु इति दयालु अर्थात् एकं तु योग्यं हृदयमस्ति तस्य मनः तादृशम् उत्तममस्ति तादृशः हृदयालु इति प्रयोगः भवति पुनः द्वितीयं रूपम् अस्ति हृदयी इति इन् प्रत्ययः भवति चेत् हृदय इन् हृदयिन् इति नकारान्तरूपं भवति हृदयिन् तस्य प्रथम एकवचने हृदयी इति रूपं भवति ठन् प्रत्ययः इति भवति चेत् ठन् प्रत्ययः भवति चेत् ठकारस्य इक आदेशः हृदय इक यस्य चैत्य अकारलोपः हृदयिक इति रूपं भवति हृदयिकः सुप्रत्यय विसर्गे हृदयिकः मतुप्पु भवति चेत् हृदयमत् मकारस्य मातुपदायार्मतो इति वार्तिकेन सूत्रेण वकारादेशः हृदयवत् तत्र नुमागमः उपधा दीर्घः संयोगान्तस्य लोपः इत्यादिकं भूत्वा हृदयवान् इति रूपं भवति हृदयवान् इति रूपं भवति हृदयवान् राइट अग्रिमं रूपम् अस्ति अग्रिमं वार्तिकं किमस्ति अग्रिमं वार्तिकं शीतोष्ण तृप्रेभ्यस्तदसहने इति वार्तिकं शीतोष्ण तृप्रेभ्यः तदसहने इति अग्रिमं वार्तिकं पंचमं वार्तिकम् एतत् पंचमं वार्तिकं तत्र तस्य अर्थः किं भवति शीत उष्ण तिप्र तृप्र शब्दः रक् प्रत्ययान्तः शब्दः अस्ति शीत उष्ण तथा तृप्र शब्देभ्यः आलु असहनार्थे असहनं सहन कर्तुं न शक्नोति इत्यर्थे शीत उष्ण तृप्रेभ्यः असहने अर्थे पूर्वमुक्तं तदेव आलुः
इति प्रत्ययः भवति। आलुः इति प्रत्ययः भवति तत्र। असहने आलु तन्न सहते अर्थात् शीतोष्णतृप्रेभ्यः तन्न सहते इत्यर्थे किं भवति? शीत उष्ण तृप्र एभ्यः द्वितीयान्तेभ्यः न सहते इत्यर्थे च आलुः वक्तव्य इत्यर्थः इति तत्र मनोरमायां दत्तमस्ति। भवन्तः द्रष्टुं शक्नुवन्ति। पश्यन्तु, शीत उष्ण तृप्र एभ्यः द्वितीयान्तेभ्यः न सहते इत्यर्थे च आलुः वक्तव्यः। आलुः वक्तव्यः। तत्र प्रथमम् उदाहरणम् अस्ति शीतालुः। शीतालुः कस्य एवम् अस्ति? शीतकालः न सहते, सोढुं न शक्यते, अनारोग्यं भवति। यदि तादृशः भवति चेत् सः शीतालुः भवति। शीतालु शीतालुः। शीतशब्दात् आलु प्रत्ययः भवति, तत्र स्पष्टं, तत्र विशेषतया किमपि वक्तव्यं नास्ति। शीतशब्दात् आलु भवति चेत् यस्य इति चेत् अकारलोपः शीतालु इति शब्दः भवति। एवं द्वितीयः शब्दः उष्णालु। उष्णं न सहते, यः उष्णं सोढुं न शक्नोति, उष्णं न सहते इत्यर्थे, उष्णं न सहते इत्यर्थे उष्णशब्दात् आलु प्रत्ययः उष्णालु इति प्रयोगः। उष्णालु उष्णालु उष्णं न सहते इति उष्णालु। तृप्रालु इति शब्दः अस्ति। तृप्रालु तृप्रशब्दः। तृप्रशब्दस्य तत्र प्रत्ययः उक्तं स्पायितिञ्चि इति उणादिसूत्रं। स्पायितिञ्चि इति रक् प्रत्ययान्तशब्दः सः। तृप् तृप रक् तृप्र। तृप्रः पुरोडाशः। तृप्रः नाम पुरोडाशः। तृप्रो नाम पुरोडाशः। यदा वयं जानीमः यज्ञेषु हविर्रूपेण यत् समर्पयति पुरोडाशः इति, सः पुरोडाशः। तृप्रः पुरोडाशः। तं न सहते, तं न सहते इति तृप्रालुः। तृप्रालुः इति एकः अर्थः। तृप्रं तृप्रशब्दस्य कष्टम् इत्यपि अर्थः अस्ति। दुःखम् इत्यपि अर्थः अस्ति। तृप्रशब्दस्य दुःखम् इत्यपि कष्टम् इत्यपि अर्थः अस्ति। तर्हि तस्मिन् अर्थेपि तृप्रालु इति भवति। कष्टं न सहते इति तृप्रालु। तृप्रं न सहते इत्युक्ते कष्टं न सहते इत्यर्थेपि अयं शब्दः भवति। तृप्रालु इति शब्दः भवति। तृप्रालु। तर्हि तदेव स्पायिधिञ्चि इति रक् प्रत्ययः, तृप्र इति शब्दः। तृप्रशब्दः पुरोडाशः इत्यर्थे। तं न सहते इति तृप्रालुः। तृप्रम् इति शब्दस्य दुःखम् इति माधवः, कष्टं दुःखम् इत्यर्थः। तस्मिन् अर्थेपि तृप्रशब्दस्य प्रयोगः भवति। तर्हि तृप्रालु इत्युक्ते दुःखं न सहते इति तृप्रालु इति माधवाचार्यस्य पक्षः। हिमात् चेलुः। हिमात् च एलुः। चेलुः प्रत्ययः वा एलुः वा? हिमशब्दात् असहने अर्थे चेलु, चेलु एव प्रत्ययः। हिमात् चेलु, चकारस्य संज्ञालोपः भवति। एलु इति अवशिष्यते। हिमशब्दात् द्वितीयान्तात् न सहते इत्यर्थे चेलुः स्यात् इत्यर्थः। मनोरमायाम् अस्ति। हिमशब्दात् द्वितीयान्तात्
न सहते इत्यर्थे चेलुः स्यात्। मनोरमा पश्यतु, चेलु इति प्रत्ययः, चेलु इति प्रत्यये चकारस्य संज्ञा भवति। चकारस्य संज्ञा भवति चेत् एलुः इति अवशिष्यते। एलुः, एलुः इति अवशिष्यते। तर्हि हिमं न सहते, हिमं न सहते इत्यर्थे, हिमं न सहते इत्यर्थे किं भवति? हिमशब्दात् चेलु प्रत्ययः भवति। हिम चेलु, चकारस्य संज्ञालोपः। हिम एलु, यस्य इति चेत् अकारलोपः। हिमेलु इति प्रातिपदिकं, हिमेलु। तस्मात् सुप्रत्यये रुत्वे विसर्गे हिमेलुः इति रूपं भवति। हिमेलुः। हिमेलुः इति रूपं भवति। अग्रिमं सूत्रं वार्तिकं बलादूलः। बलं न सहते इत्यर्थे ऊल प्रत्ययः, ऊलः, बलादूलः तन्न सहते, बलं न सहते इत्यर्थे, बलं न सहते इत्यर्थे बलशब्दात् ऊल प्रत्ययः भवति। ऊलः। तर्हि बलं न सहते इति बलूलः इति रूपं। बलूलः, बलं न सहते, असहने अर्थे द्वितीयान्त बलशब्दात् ऊल प्रत्ययः भवति। बलं न सहते, बल शब्दात्, बलशब्दात् ऊल, बल ऊल, यस्य इति चेत् अकारलोपः। बलूल इति शब्दः भवति। बलूलः। तदनन्तरम् अग्रिमं वार्तिकं वातात् समूहे च, समूहार्थे, अनन्तरं न सहते इत्यर्थे च। वातशब्दात् अर्थद्वये, षष्ट्यन्तात् वातशब्दात् समूहे अर्थे, द्वितीयान्तात् वातशब्दात् न सहते इत्यर्थे च ऊल प्रत्ययः वाच्यः इत्यर्थः। तत्र अर्थद्वयं पश्यतु, एतत् पठतु। षष्ट्यन्तात् वातशब्दात् समूहे अर्थे, द्वितीयान्तात् वातशब्दात् न सहते इत्यर्थे च किं भवति? ऊल इति प्रत्ययः भवति। ऊल प्रत्ययः वाच्यः। अर्थद्वयं समूहार्थे, वातानां समूहः, वातं न सहते इति अर्थद्वये ऊल प्रत्ययः भवति। ऊल प्रत्ययः भवति। तर्हि तत्र वातात् समूहे च वातं न सहते अथवा वातस्य समूहो वा इत्यर्थे वातूलः इति शब्दः। वातूलः, वातं, वातं न सहते, वातस्य समूहो वा इत्यर्थे वातशब्दात् ऊलच्, ऊल प्रत्ययः, ऊल। तर्हि वात ऊल, वात ऊल, वातूल, सुप्रत्ययरुत्ते विसर्गे वातूलः। वातं न सहते, वातस्य समूहो वा वातूलः इति। तत्र अन्तिमं वार्तिकं, नवमं वार्तिकं किमस्ति? तप् पर्वमरुद्भ्याम् इति। तप् पर्वमरुद्भ्याम् इति वार्तिकम्। पर्वमरुद्भ्यां, पर्वशब्दः मरुद्शब्दः, पर्वमरुद्भ्यां तप् प्रत्ययः वक्तव्यः इत्यर्थः। किं किमस्ति?
पर्वशब्दात् मरुत् शब्दात् पर्वशब्दात् मरुत् शब्दात् किं भवति तत्र तप् तप् इति प्रत्ययः भवति तप् पर्वतः इति शब्दः पर्वतः पर्वतः इति शब्दः तत्र कस्मिन् अर्थे भवति तत्र तप्पु वक्तव्यः तप्पु वक्तव्यः तत्र पर्वतः इति शब्दः भवति पर्वाणि अस्य सन्ति इति पर्वन् शब्दात् तकारः भवति तप्पु प्रत्ययः भवति पर्वाणि पूर्वं पक्षाणि आसन् पर्वतानां तदनन्तरं पुनः अग्रे इन्द्रः कर्तितवान् सर्वम् इति वदति तर्हि पर्वाणि अस्य सन्ति इति पर्वन् शब्दात् तप् प्रत्ययः तप् पकारस्य लोपः पर्वन्त नकारस्यापि लोपः न लोपप्रातिपदिकान्तस्य नकारस्यापि लोपः तर्हि पर्वत मरुत्तः इति अस्ति कस्यचित् राज्ञः नाम अस्ति सः मरुत्तः इति कस्यचित् नाम अस्ति तत्र तेन मरुतः अस्य परिवेष्टारः सन्ति मरुतः अस्य परिवेष्टारः सन्ति इत्यर्थे मरुत् शब्दात् तप् मरुत् शब्दात् तप् मरुत्तः इति अग्रिमं सूत्रम् ऊर्णायायुस् इति अग्रिमं सूत्रम् ऊर्णायायुस् युस् ऊर्णायायुस् इति तदस्य अस्ति अस्मिन् इति अनुवर्तते तत्र किमस्ति युस् इति प्रत्ययः विधीयते ऊर्णशब्दात् अनन्तरम् ऊर्णशब्दात् मत्वर्थे युस् प्रत्ययः स्यात् इति सूत्रार्थः ऊर्णशब्दात् ऊर्णायुशब्द तत्र एवमस्ति तत्र कश्चन विषयः सित्वात् पदत्वं पदसंज्ञा भवति चेत् तत्र भसंज्ञा न भवति तदेव अस्ति तस्य महत्त्वं नाम तत्र किमस्ति युस् इति प्रत्ययः सित् अस्ति सकारः इत् अस्ति तत्र युस् प्रत्ययः सित् अस्ति सकारः इत् अस्ति सित् अस्ति चेत् स्थिति च इति सूत्रेण तत्र भसंज्ञा भवितुम् अर्हति स्थिति च इति सूत्रेण भसंज्ञा भवितुम् अर्हति परन्तु तस्य भसंज्ञायाः तसौ मत्वर्थे तत्सूत्रं वयं पूर्वं पठितवन्तः तसौ मत्वर्थे इति सूत्रेण तस्य बाधा भवति स्थिति च इति सूत्रस्य बाधा भवति तसौ मत्वर्थे इति सूत्रेण पदसंज्ञा भवति भसंज्ञा न भवति तत्र उभयमपि भवितुम् अर्हति स्थिति च इति भसंज्ञापि भवितुम् अर्हति तसौ मत्वर्थे इति पदसंज्ञापि भवति परन्तु तसौ मत्वर्थे इति परं सूत्रं तेन कारणेन तत्र भसंज्ञा भवति क्षम्यतां पदसंज्ञा भवति इति कृत्वा भसंज्ञा नास्ति सो आकारलोपः न भवति ऊर्णा इति शब्दस्य अन्तिम आकारस्य लोपः न भवति यस्येति च इति सूत्रस्य प्रवृत्ति अत्र न भवति किमर्थं न भवति यस्येति च यत्र भसंज्ञा भवति तत्रैव यस्येति च भवति पदसंज्ञा अस्ति चेत् भसंज्ञा न भवति एकस्य एका एव संज्ञा भवति तर्हि तदेव तत्र उक्तं स्थित्वात् पदत्वम् इति
अर्थात् युस् इति प्रत्ययः सिप् प्रत्ययः अस्ति। सित्वाद् किं भवति? पतत्वम् पतत्वम् उक्तम्। अत्र ऊर्णा ऊर्णा अस्ति इति ऊर्णा ऊर्णाः सन्ति। यः ऊर्णं नाम तन्तु। यदा ऊर्णायु नाम स्पैडर् अपि भवितुमर्हति। ऊर्णायुः लूता यस्य ऊर्णाः सन्ति तत्सर्वं तन्तु अस्य अस्ति इति ऊर्णा ऊर्णा शब्दः युस् सकारस्य लोपः ऊर्णायु ऊर्णायु ऊर्णायु। अत्र छन्दसि इति केचित् अनुवर्तयन्ति। अस्मिन् विषये केचन विदुषाम् अभिप्रायः केषाञ्चन विदुषाम् अभिप्रायः एवमस्ति। अयं प्रयोगः छन्दसि वेदेषु भवति इति केषाञ्चन आचार्याणां मतं। तदेव वदति अत्र छन्दसि इति केचित् अनुवर्तयन्ति। अर्थात् अयं प्रयोगः एषः विषयः वैदिकः विषयः इति तत्र भवति इति केचन अभिप्रायः। युक्तं च एतत्। सः अभिप्रायः योग्यः। किमर्थं योग्यः? कारणम् आचार्यः लौकिकशब्दानां कृते युस् प्रत्ययः इतोपि पूर्वमेकेन सूत्रेण कृतवान् अस्ति। तदग्रे वयं पठामः। अहं शुभमोर्युस् इति एकं सूत्रमस्ति। अहं शुभमोर्युस् इति। यदि अयं शब्दः लौकिकस्य कृते केवलम् अस्ति चेत् अहं शुभमोर्युस् इत्यत्र अहं शुभ अनन्तरम् ऊर्ण इति शब्दत्रयमपि गृहीत्वा ऊर्णग्रहणं तत्रैव कर्तुं शक्यमासीत्। कारणं तत्र अहम् अनन्तरं शुभ एतयोः द्वयोः प्रयोगः आचार्यः तत्र कृतवान् अस्ति। युस् प्रत्ययः विहितवान्। तर्हि यदि अयं शब्दः केवलं लौकिकप्रयोगः अस्ति चेत् अहं शुभ इति शब्दद्वयमस्ति। तेन सह अहं शुभ ऊर्णोर्युस् इति कर्तुं शक्यमासीत्। ऊर्णशब्दः तत्रापि योजयित्वा तत्र विशेषतया पृथक् सूत्रग्रहणस्य आवश्यकता नासीत्। तर्हि पृथक् सूत्रग्रहणस्य करणेन पृथक् योगकरणेन अस्माभिः किं ज्ञातव्यम्? अयं विषयः छन्दसि इति यः यद् मतमस्ति तद् मतं योग्यमस्ति। तद् योग्यं स्यात्। अर्थात् अयं प्रयोगः छन्दसि भवति इति अस्ति। स्वीकरणं योग्यं भवति इति मनोरमाकारस्य। अग्रिमं सूत्रं वाचोग्मिनिः इति अग्रिमं सूत्रम्। वाचोग्मिनिः अग्रिमं सूत्रम्। वाचः ग्मिनि प्रत्ययविधायकं सूत्रम्। तदस्य अस्ति अस्मिन् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकादित्यादिकं यथा पूर्वं भवति। वाच शब्दात् मत्वर्थे ग्मिनि प्रत्ययात् इत्यर्थः। वाच शब्दात् मत्वर्थे ग्मिनि प्रत्ययः स्यात् इत्यर्थः। नकारादिकारः उच्चारणार्थः। ग्मिनि इत्यत्र अन्तिम इकारः उच्चारणार्थः। तर्हि ग्मिन् इति नकारान्तः अवशिष्यते। गकारस्य संज्ञा तु न भवति। लशक्वा तद्धिते इति तत्र अस्ति। कवर्गस्य तद्धितप्रत्ययः अस्ति खलु। तेन कारणेन गकारस्य संज्ञा न भवति। तर्हि ग्मीन्
इति तिष्ठति। वाग्मी इति रूपं, वाग्मी वाग्मी इति रूपं भवति। वाग्मी अर्थात वाक् अस्य अस्ति इति सम्यक् वदति यः सः वाग्मी। वाक् अस्य अस्ति इति वाग्मी। वाच इति शब्दः, वाच शब्दात् ग्मिनि प्रत्ययः। वाक् तत्र चोः कुः चकारस्य कुत्वं भवति, तर्हि वाक् ग्मिन् इति भवति। वाक् ग्मिन्। तदनन्तरं तस्य गकारस्य झस्त्वं भवति, तर्हि वाग्मी इति भवति। वाग्मी इति गकारद्वयं भवति। वाग्मी इति शब्दः, वाग्मी। एवमस्ति। एवं वाग्मी इति। केषाञ्चन आचार्याणां मतानुसारं तत्र किञ्चित् एवं विशेषतः अस्ति। तत्र मिनि इति प्रत्ययः भवति इति भवति। वाक् मिनिः वाग्मी इति, परन्तु तद् अङ्गीकृतं नास्ति। एतदेव रूपं शुद्धं वाग्मी इति। तत्र गकारद्वयं भवति, वाग्मी इति भवति। गकारद्वयं भवति वाग्मी इति। अस्तु, वाग्मी इति शब्दः वाग्मिन् इति मूलशब्दः भवति। वाग्मिन् इति नकारान्तशब्दः, तस्य पुनः वाग्मिन् इति नकारान्तशब्दस्य अग्रे तत्र प्रतिक्रिया भूत्वा वाग्मी इति प्रथमा एकवचनं। यो हि सम्यक् बहुभाषते वाग्मी इत्येव स भवति। अग्रिम आलजाडचौ बहुभाषिणी इति अग्रिमं सूत्रम्। आलजाडचौ बहुभाषिणी इति। वाचालः वाचाटः इति शब्दद्वयं कुत्सितार्थे अस्ति। पूर्वं वाचालः इति उत्तमार्थे आसीत्, पुनः कालपरिवर्तनेन वाचालः इति शब्दः कुत्सितं बहुभाषते इति वाचालः। यः सम्यक् वदति सः वाग्मी इति अभवत्। पूर्वं तथा नासीत्। वाचालः अपि वाग्मी इत्यर्थे आसीत्, परन्तु वार्तिककारस्य कालानन्तरं तत्र अर्थपरिवर्तनं जातं, बहुभाषिणी इति अभवत्। तर्हि कथमस्ति? आलजाडजौ बहुभाषिणी। वार्तिककारः पश्यतु, सूत्रे तु कुत्सितार्थः नास्ति। सूत्रे तु आलजाडजौ बहुभाषिणी, बहु यः वदति सः वाचालः, परन्तु वार्तिककारः किं वदति? कुत्सित इति वक्तव्यम्, कुत्सित इति वक्तव्यम् इति वार्तिकम्। कुत्सितं वदति, सम्यक् न वदति। कुत्सितं बहु भाषते, सम्यक् न भाषते। कुत्सितं बहु भाषते इत्यर्थे आलजाडचौ प्रत्ययो भवतः। वाच वाच शब्दात् आलच आटच एतौ मत्वर्थे बहुभाषिणी भवति इत्यर्थः। कुत्सिते अर्थे, कुत्सिते इति वक्तव्यम् इति वार्तिकार्थः अपि योजनीयः। कुत्सिते अर्थे आलच प्रत्ययः आटच प्रत्ययः जो उभयत्रापि उभयत्रापि आलच चकारः उभयत्रापि संज्ञकः। यः व्यर्थं बकवास करोति सः वाचालः। वाचालः वाचाटः इत्यादि प्रयोगाः भवन्ति। तत्र पश्यतु कथमस्ति। वाक् वाच इति शब्दः, वाच शब्दात् आलच, वाच आलच चकारस्य लोपः, वाच आला वाचाला। कुत्सितं बहुभाषते इत्यर्थे।
आलच् प्रत्ययः चेत् वाचालः। आटच् प्रत्ययः भवति चेत् वाच आटच्, वाच आटच्, वाचाटः, वाचाटः इति प्रयोगः भवति। वाचाटः। यस्तु यः तु सम्यक् बहुभाषते सः वाग्मी इत्येव। अर्थात् यः सम्यक् वदति, बहुभाषते परन्तु सम्यक् भाषते, तर्हि सः वाग्मी भवति। सः वाग्मी इत्येव। वाचालः न भवति सः। वाचालः इत्युक्ते कुत्सितमित्येव अर्थः भवति इति तस्य आशयः। आलचाटचौ इति। स्वामिन्नैश्वर्ये इति अग्रिमं सूत्रम्। स्वामिन्नैश्वर्ये। ऐश्वर्यवाचकात् स्वशब्दात् मत्वर्थे आमिन्, आमिनच् प्रत्ययः भवति। आमिनच् सूत्रं पश्यतु। स्वामिन् ऐश्वर्ये इति। तदस्य अस्ति इति, तदस्य अस्ति अस्मिन् इति तत्र अनुवर्तते। स्वामिन् स्वशब्दात् आमिनच् इति प्रत्ययः निपात्यते। ऐश्वर्ये इति प्रकृतिविशेषणम् इत्यभिप्रेत्याः तत्र निपात्यते। आमिनच् इति प्रत्ययः निपात्यते। स्वम् ऐश्वर्यम् अस्य अस्ति इति तद्वान् इत्यर्थे स्वामी। ऐश्वर्य इत्युक्ते धनवान् इत्यर्थे स्वामी न भवति। धनवान् न। ऐश्वर्यमपि ईश्वरता। ऐश्वर्यम् अस्य अस्ति इत्यर्थे स्वं शब्दस्य अत्र नियन्ता इत्यर्थः। नियन्ता स्वामी, मालिक। स्वं, स्वं नाम ऐश्वर्यम् अस्य अस्ति इति स्व इति शब्दात् आमिनच्। आमिनच् इत्यत्र चक्रस्य संज्ञालोपः, नकारस्य उच्चारणार्थत्वं, तर्हि आमिन् इति अवशिष्यते। स्व आमिन्, स्व आमिन्, स्व आमिन् इति तिष्ठति। तर्हि तत्र स्वामिन् इति प्रातिपदिकं भवति। स्वामिन्, स्वामिन् इति प्रातिपदिकं भवति। स्वामिन् इति भवति चेत् नकारान्तशब्दः प्रथम एकवचनं स्वामी सुप्रत्ययः। स्वामी, स्वामिनौ, स्वामिनः इति सिद्धरूपम्। स्वामी, स्वामिनौ, स्वामिनः इति सिद्धरूपं भवति। अग्रिमं सूत्रम् अर्ष आदिभ्यो अच्। अर्ष आदिभ्यो अच् गणपाठः द्रष्टव्यः भवति। तत्र अर्ष आदिभ्यः इति गणः अस्ति। अर्षस्, रस्, तुन्द, चतुर, फलित, जटा, घटा, घाटा, अभ्र, अघ, कर्दम, अम्ल, लवण एते शब्दाः अर्षादिगणपठित शब्दाः। एतेभ्यः शब्देभ्यः किं भवति? एतेभ्यः शब्देभ्यः तत्र अर्षशब्दाः आदिः येषाम् इति। एतेभ्यः शब्देभ्यः
अच् प्रत्ययः भवति। अच् प्रत्ययः भवति। अर्षस् अर्षस् इति रोगः, मूलव्याधिः। अर्षस् आदि गणपठितशब्देभ्यः तत्र किं भवति, मत्वर्थे अच् प्रत्ययः स्यात् इत्यर्थः। अर्षांसि अस्य विद्यन्ते। अर्षांसि, अर्षः अर्षसि अर्षांसि अर्थात् मूलव्याधिः यस्य अस्ति सः अर्षांसि अस्य विद्यन्ते इति अर्षत् शब्दात् अच् प्रत्ययः भवति। अर्षस् इति शब्दात् अच् प्रत्ययः भवति। अर्षस् शब्दात् अच् प्रत्ययः भवति चेत् अर्षस् आ अर्षस। चकारस्य संज्ञालोपः अच् प्रत्यये, चकारः लुप्यते, अ इति अवशिष्यते। अर्षस् आ अर्षस, सुप्रत्यये रुत्वे विसर्गे अर्षसः। आकृतिगणोऽयम् इति उक्तं, तत्र अन्य आकृतिशब्दः। अयं गणः आकृतिगणः। अग्रिमं सूत्रं द्वन्द्वो उपतापगर्ह्यात् प्राणिस्थानिः इति अग्रिमं सूत्रम्। द्वन्द्व उपतापगर्ह्यात्, द्वन्द्वोपतापगर्ह्यात् प्राणिस्थात् इनिः इति प्रत्ययः। द्वन्द्वसमासात् उपतापवाचकात् गर्ह्यवाचकात् च प्राणिस्थविषयेभ्यः मध्ये इनि प्रत्ययः स्यात् इत्यर्थः। द्वन्द्वसमासात् उपतापवाचकात् गर्ह्यवाचकात्, तदेव द्वन्द्वोपतापगर्ह्यात् इति। द्वन्द्वसमासः यत्र भवति उपतापवाचकात् गर्ह्यवाचकात् प्राणिस्थविषयेभ्यः, प्राणिस्थविषयेभ्यः, प्राणिस्थविषयेभ्यः इत्युक्ते विषयः नाम द्वन्द्वनिष्पन्न रोगवाचक एवं उपताप नाम रोगवाचकः, गर्ह्य नाम निन्दा। प्राणिशब्दात् किं भवति, मत्वर्थे इन् प्रत्ययः भवति। उदाहरणेन पश्यामः वयं। सर्वं प्राणिस्थ, प्राणिसम्बन्धी अस्ति चेत् भवति, प्राणिसम्बन्धी प्राणिविषये द्वन्द्वस्य उदाहरणमस्ति कटकवलयिनी इति उदाहरणं। कटकवलयिनी, कटकवलयिनी इत्युक्ते यस्य हस्ते हस्ते पादे कटकश्च वलयं च कटकवलयं तदस्य अस्ति इति कटकवलयिनी। कटकं नाम हस्ते यद् धरति तत् कटकं भवति, पादे यद् धरति तद् भवति वलयम्। हस्ते यद् धरति तत् कटकं, पादे यद् धरति वलयम् इत्युच्यते। कटकश्च वलयं च कटकवलयम्। कटकश्च वलयं च कटकवलयम्। कटकवलयं तदस्य अस्ति इति, तदस्य अस्ति इति कटकवलय शब्दात् इनि प्रत्ययः। कटकवलय शब्दात् इनि प्रत्ययः। कटकवलय इनि, इन् भवति, इनि इति इन्। तर्हि कटकवलयिन् इति शब्दः भवति। कटकवलयिन्, कटकवलयिन् शब्दात् स्त्रीत्व विवक्षायां ङीप्। कटकवलयिन् शब्दात् ङीप् प्रत्ययात् प्रत्ययः कटकवलय, कटकवलयिन् ङीप् कटकवलयिनी, ङीष् ङीष् प्रत्ययः भवति।
क्षम्यतां ङीप् ङीप् प्रत्ययः भवति कटकवलयिनी कटकवलयिनी इति शब्दः भवति सुप्रत्यये तत् स्त्रीलिङ्गे प्रथम एकवचने कटकवलयिनी इति रूपं भवति तद्वदेव अपर एकद्वन्द्वसमासः अस्ति शङ्ख शङ्खनूपुरिणी शङ्खनूपुरिणी इति शङ्खः शङ्खश्च नूपुरश्च शङ्खश्च नूपुरश्च इति शङ्खनूपुरं तदस्य अस्ति यस्य हस्ते शङ्खः अपि भवति तदनन्तरं तस्य हस्ते नूपुरश्च भवति शङ्खः अपि भवति नूपुरः भवति नूपुरो नाम पायल् नूपुरं नाम पायल् शङ्खनूपुरिणी इति प्रयोगः शङ्ख शङ्खश्च नूपुरश्च शङ्खनूपुरं शङ्खश्च नूपुरश्च शङ्खनूपुरं तस्य अस्ति शङ्खनूपुरात् इन्न ङीप् शङ्खनूपुरशब्दात् इन्न ङीप् इन्न ङीप् तत् किं भवति शङ्खनूपुरिन् ई शङ्खनूपुरिणी नकारस्य नकारः शङ्खनूपुरिणी शङ्खनूपुरिणी इति उपतापः रोगः उपतापः नाम रोगः रोगार्थे विभवति यदा कुष्ठं कुष्ठम् अस्य अस्ति इत्यर्थे कुष्ठी कुष्ठम् अस्य अस्ति इत्यर्थे कुष्ठशब्दात् इन् प्रत्ययः कुष्ठशब्दात् इन् प्रत्ययः भवति चेत् कुष्ठिन् इति प्रातिपदिकं भवति कुष्ठिन् इति प्रातिपदिकं भवति कुष्ठिन् इति प्रातिपदिकं भवति चेत् कुष्ठी कुष्ठिनी कुष्ठी कुष्ठिनौ कुष्ठिनः अपरः किलासी किलासी अपि किलास शब्दः अपि कुष्ठपर्यायवाचकः कुष्ठस्य अपरः कश्चन प्रकारः किलासी इति कुष्ठम् एवमेव किलासः अस्य अस्ति इति किलासी किलासी किलासिन् इति शब्दः गर्ह्यं निन्द्यम् इत्यर्थे ककुतावर्ती काकतालुकी इति शब्दद्वयम् यस्य यस्य स्कन्धे कश्चन दोषः अस्ति तर्हि ककुते आवर्तः ककुतावर्तः सः अस्य अस्ति इति ककुते आवर्तः स्कन्धयोः कश्चन मैन्युफैक्चरिंग डिफेक्ट कश्चन सम्यक् नास्ति तर्हि ककुत ककुते आवर्तः ककुतावर्तः सः अस्य अस्ति इति ककुतावर्तन् इति ककुतावर्तिन् इति प्रातिपदिकं भवति ककुतावर्तिन् इति प्रातिपदिकं भवति ककुतावर्ती इति प्रथमा एकवचनं रूपम् काकतालुकी यस्य काकस्य इव तालुके तालुकमस्ति काकस्य इव तालुके इति काकतालुके सर्वं निन्दा अस्ति निन्दार्थशब्दाः एते काकस्य इव तालुके यस्याः इति काकतालुके काकतालुकी इति प्रयोगः काकतालुकशब्दः काकतालुकशब्दात् इन् काकतालुकी काकतालुकिन् इति नकारान्तशब्दः काकतालुकिन् प्रथम एकवचने काकतालुकी इति
तस्य जलप्रयोजनं वयं श्वः पश्यामः।